इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः गणेश हेगडे। आदौ मुख्यवार्ताः। राष्ट्रपतिपदासीनया द्रौपदी मुर्मू इत्यनया उक्तं यत् प्रौद्योगिक्यां पशुचिकित्सायाः परिचर्यायाः च क्षेत्रे क्रान्तिकारी परिवर्तनम् आनेतुं क्षमता वर्तते। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः श्वः समायोक्ष्यमाणे क्वाड विदेशमन्त्रिणाम् उपवेशने भागं ग्रहीतुम् अमेरिकादेशस्य 3-दिवसीयायाम् आधिकारिक्यां यात्रायां गमिष्यति। विगतदिनद्वये निरन्तरं प्रचण्डवृष्ट्या सम्पूर्णे हिमाचलप्रदेशे दैनन्दिनजीवनं भृशं बाधितं जातम्। ऋतुविभागस्य अनुसारं दिल्ली, पंजाब, उत्तराखण्ड इत्यादिषु जुलै मासस्य 5 दिनाङ्कपर्यन्तम् अतिवृष्टिः भविष्यति। अपि च सम्पूर्णे यूरोपे तापतरङ्गः प्रचलति। अस्मिन् दक्षिण स्पेन् देशः सर्वाधिकं प्रभावितः अस्ति। तत्र तापमानं प्रायः 46 डिग्री सेल्सियस् पर्यन्तं जातम्। अथ वार्ताः विस्तरेण। राष्ट्रपतिपदासीनया द्रौपदी मुर्मू इत्यनया उक्तं यत् प्रौद्योगिक्यां पशुचिकित्सायाः परिचर्यायाः च क्षेत्रे क्रान्तिकारी परिवर्तनम् आनेतुं क्षमता वर्तते। अद्य उत्तरप्रदेशस्य बरेलीनगरे भारतीय पशुचिकित्सा संशोधन संस्थायाः 11तमं दीक्षान्तसमारोहं सम्बोधयन्ती द्रौपदी मुर्मुः प्रावोचत् यत् प्रौद्योगिक्याः उपयोगेन देशे सर्वत्र पशुचिकित्सा चिकित्सालयाः सशक्ताः भवितुम् अर्हन्ति। राष्ट्रपतिः मुर्मुः प्रोक्तवती यत् जीनोम सम्पादनस्य, भ्रूणस्थापन प्रौद्योगिक्याः, कृत्रिमबुद्धेः च विश्लेषणम् इत्यादयः अस्मिन् क्षेत्रे क्रान्तिकारी परिवर्तनम् आनेतुं शक्नुवन्ति। टेक्नोलॉजी अन्य क्षेत्र की तरह पशु चिकित्सा और देखभाल में भी क्रांतिकारी परिवर्तन लाने की क्षमता रखती है। टेक्नोलॉजी के प्रयोग से देश भर के पशु चिकित्साओं को सशक्त बनाया जा सकता है। जीनोम एडिटिंग, एम्ब्रॉय ट्रांसफर टेक्नोलॉजीज, आर्टिफिशियल इंटेलिजेंस, बिग डेटा एनालिटिक्स जैसे टेक्नोलॉजी की प्रयोग से इस क्षेत्रों में क्रांतिकारी बदलाव ला जा सकते हैं। राष्ट्रपतिः अवदत् अद्य वन हेल्थ इत्येषा अवधारणा सम्पूर्णे विश्वे महत्त्वं प्राप्नोति। अस्याम् अवधारणायां मनुष्याः, गृहस्थ वन्यपशवः च वन्यवनस्पतयः, व्यापक पर्यावरणं च इत्येते सर्वेपि परस्पर निर्भराः इति मन्यते। केन्द्रीय कृषिकल्याण मंत्री शिवराज सिंह चौहानः उक्तवान् यत् भारतीय पशुचिकित्सा संशोधन संस्थायाः शोधकार्यं रोगनिदानं च विश्वाय दिशां प्रदत्तम्। अस्याः संस्थायाः न केवलं पशुचिकित्सा संशोधने अपितु ग्रामीण विकासे अपि प्रमुखा भूमिका वर्तते। विदेशमन्त्री डॉ सुब्रह्मण्यम जयशंकरः अमेरिकादेशस्य 15 यात्रायां गमिष्यति। अमेरिकादेशीय विदेशमन्त्रिणः मार्को रूबियो इत्येतस्य निमन्त्रणे अद्य प्रभृति 3-दिवसीयायाम् आधिकारिक्यां यात्रायां डॉ जयशंकरः अद्य अमेरिकादेशं सम्प्राप्नोत्। एतद् यात्रान्तर्गतं डॉ जयशंकरः श्वः समायोक्ष्यमाणे क्वाड विदेशमन्त्रिणाम् उपवेशने भागं गृहीष्यति। विदेशमन्त्रालयस्य वक्तव्यानुसारेण क्वाड समूहः हिंद प्रशान्तस्य सामूहिक दृष्टिकोणस्य संवर्धनाय 9 प्रस्तावेषु ध्यानकेन्द्रीकरणं करिष्यति। अवधेयं यत् एतत् उपवेशनं पहलगाम आक्रमणानन्तरं क्वाड मन्त्रिणां प्रथमम् उपवेशनं वर्तते। प्रधानमन्त्री नरेन्द्र मोदी बुधवासरात् आरभ्य घाना, त्रिनिदाद टोबैगो च अर्जेंटीना, ब्राजील, नमीबिया इति 5 राष्ट्राणां यात्रायां भविष्यति। नवदिल्ल्यां विशिष्ट वार्ताहरसंवादं सम्बोधयन् विदेशमन्त्रालयस्य आर्थिक सम्बन्धसचिवः दम्मू रविः अवदत् यत् प्रधानमन्त्री 5 राष्ट्राणां यात्रायाः प्रथमे चरणे आगामि मासस्य 2-3 दिनाङ्के घानादेशस्य यात्रां करिष्यति। एतत् तस्य प्रथमा द्विपक्षीया यात्रा भविष्यति। सः अवदत् यत् श्रीमोदी घानादेशस्य राष्ट्रपतिना सह वार्तालापं करिष्यति। द्वयोः राष्ट्रयोः सशक्त द्विपक्षीय सहभागितायाः समीक्षा भविष्यति तथा च आर्थिक, ऊर्जा, रक्षा सहकार्यं, विकास सहकार्य सहभागितां च वर्धयितुं बहुविध चर्चा भविष्यति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते।
सममेव अयं कार्यक्रमः आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूस् ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य हूलदिवसावसरे आदिवासी समुदायस्य स्वतन्त्रता सेनानिभ्यः श्रद्धाञ्जलिं समार्पयत्। एकस्मिन् अन्तर्जालीय सन्देशे श्री मोदी अवदत् यत् अयं दिवसः सर्वेभ्यः सीडो कान्हू चान्द भैरव फूलो झानो सहितानाम् आदिवासी समुदायानां स्वातन्त्र्यसेनानीनाम् अदम्य साहसस्य उल्लेखनीय शौर्यस्य च स्मरणं करोति। सः इदमपि प्रावोचत् यत् ते विदेशीय शासनविरुद्धं युद्धं कुर्वन्तः स्वप्राणान् त्यक्तवन्तः तेषां वीरतायाः गाथा राष्ट्रस्य प्रत्येकं जनं सन्ततिं च प्रेरयिष्यति इति। तेलंगाना राज्यस्य संगारेड्डी मण्डले एकस्मिन् बृहद् रासायनिक औद्योगिक एकक विस्फोट घटनायां 12 श्रमिकाः मृताः 26 जनाः व्रणिताः अभवन्। एतेन विस्फोटेन विशालः अग्निः उत्पन्नः येनाग्निना सिगाची केमिकल्स् इति परिसरः आक्रान्तो अभवत्। राष्ट्रिय आपदोद्धारदलेन राज्य आपदोद्धारदलेन च मिलित्वा स्थानीय प्रशासनस्य सहयोगेन च रक्षाकार्यं प्रचलति। राज्यस्य श्रममन्त्री विवेक वेंकटस्वामी उक्तवान् यत् घटनायाः कारणान्वेषणं प्रचलति। मुख्यमंत्री रेवंत रेड्डी आहतानां कृते उत्तमचिकित्सा सहायतां दातुम् अधिकारिभ्यः निर्देशं दत्तवान्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः एवं प्रधानमन्त्री नरेन्द्र मोदी अस्यां घटनायां पीडितानां कृते शोकसंवेदनाः प्रकटितवन्तौ। अन्तर्जालीय सन्देशे राष्ट्रपति मुर्मुना उक्तं यत् सा दुःखद घटनायाः विषये अतीव दुःखिता अस्ति। शोकग्रस्त परिवारेभ्यः सा समर्थनं प्रकटितवती। सा आहतानां शीघ्रं स्वस्थतायै प्रार्थनां कृतवती। श्रीमोदिना प्रधानमन्त्री राष्ट्रिय आपदुद्धार कोषात् प्रत्येकस्य मृतस्य निकटजनानां कृते अनुग्रह राशिरूपेण 2,00,000 दुर्घटनायां व्रणितानां कृते 50,000 रूप्यकाणां च अनुग्रहः घोषितः। वित्तमन्त्री निर्मला सीतारामन वर्या जुलै मासस्य 5 दिनाङ्कपर्यन्तं स्पेन पोर्तुगाल ब्राजील देशानाम् आधिकारिक यात्रायां वर्तते। स्पेन देशस्य यात्रायाः समये मन्त्री संयुक्तराष्ट्रसङ्घेन आयोजिते विकासाय वित्तपोषणम् इत्यस्मिन् विषये चतुर्थे अन्ताराष्ट्रिय सम्मेलने FFD4 इत्यस्मिन् भागं गृहीत्वा स्ववक्तव्यं दास्यति। सम्मेलने नूतनानां विषयाणां तथा च स्थायि विकासलक्ष्याणां पूर्णतया कार्यान्वयनस्य तत्कालीन आवश्यकता, अन्ताराष्ट्रिय वित्तीय संरचनायाः पुनरुत्थानस्य च समर्थनं भविष्यति। विगत दिनद्वये निरन्तरं प्रचण्डवृष्ट्या सम्पूर्णे हिमाचलप्रदेशे दैनन्दिनजीवनं भृशं बाधितं जातम्। राज्यस्य विभिन्नेभ्यः भागेभ्यः नदीषु जलस्तरस्य संवर्धनस्य, भूस्खलनस्य, भवनानां पतनस्य च घटनाः घटिताः सन्ति। प्रशासनेन जनेभ्यः सतर्कतायाः आग्रहः कृतः। अत्यधिकवृष्टेः पूर्वानुमानस्य कारणात् भूस्खलनस्य च सम्भावनायाः कारणात् च अद्य हिमाचलस्य 4 मण्डलानां सर्वाः शैक्षणिकसंस्थाः अद्य पिहिताः सन्ति। भारतीय ऋतुविज्ञान विभागेन अद्य झारखण्डस्य पृथक् पृथक् स्थानेषु अतिवृष्टेः तथा च शनिवासरपर्यन्तम् ओडिशा, बिहार, मध्यप्रदेश, छत्तीसगढ़ इत्येतेषु पृथक् पृथक् स्थानेषु अतिवृष्टेः सम्भावना प्रकटिता वर्तते। ऋतुविभागस्य अनुसारम् अद्य चण्डीगढ़, दिल्ली, हिमाचलप्रदेश, कोङ्कण, गोवा, महाराष्ट्र, पंजाब, उत्तरप्रदेश, उत्तराखण्ड, विदर्भ इत्यादिषु अपि एतादृशाः परिस्थितयः भविष्यन्ति। सम्पूर्णे यूरोपे तापतरङ्गः प्रचलति। तत्र अधुना तापमानं नूतनं स्तरं च स्पृशति। स्वास्थ्यसञ्चेतनाः वन्याग्निः च प्रवर्तयन्ति। अस्मिन् दक्षिण स्पेन देशः सर्वाधिकं प्रभावितः अस्ति, यत्र तापमानं प्रायः 46 डिग्री सेल्सियस् पर्यन्तं जातम्, यत् जून् मासस्य अधुना यावत् सर्वाधिकं तापमानं वर्तते। पोर्तुगाल, इटली, क्रोएशिया देशानां केषुचित् भागेषु रेड् अलर्ट् सञ्चेतना प्रसारिता वर्तते इति वार्ताः।